अधुना भारतीय शास्त्रानुसंधान पद्धति इति कार्यशालायाः आरम्भः भविष्यति। तत्र अहं वेदविज्ञान गुरुकुलस्य अध्यक्षान् प्रोफेसर् कोटेमने रामचन्द्रभट्टवर्यान् वेदिकाम् आगच्छन्तु इति आह्वयामि। तथा सेंट्रल संस्कृत यूनिवर्सिटी वीसी महोदयान् प्रोफेसर् श्रीनिवासवर्खेडि वर्यान् अपि वेदिकाम् आगच्छन्तु इति आह्वयामि। CAF शोधसंस्थानस्य अध्यक्षां प्रोफेसर् गौरी माहुलीकर महोदयामपि वेदिकाम् अलङ्करोतु इति प्रार्थनां करोमि। भारतीय शास्त्रानुसंधान पद्धतिः इति कार्यशाला द्विदिवसीया वर्तते अधुना। अत्र कार्यक्रमस्य आदौ निर्विघ्नता सम्पादनार्थं प्रार्थनां करोतु इति विश्वविद्यालयस्य व्याकरणविभागस्य डॉक्टर के नवीनम् आह्वयामि। वेदानुद्धरते जगन्निवहते भूगोलमुद्बिभ्रते दैत्यं दारयते बलिं छलयते क्षत्रक्षयं कुर्वते पौलस्त्यं जयते हलं कलयते कारुण्यमातन्वते म्लेच्छान् मूर्छयते दशाकृतिकृते कृष्णाय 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 तुभ्यं नमः। धन्यवादाः। अत्र स्वागतवचांसि व्याहर्तुम् अहं प्रोफेसर् गौरी माहुलीकर महोदयाम् अत्र आह्वयामि। दीपप्रज्वालनं तस्य अनन्तरं भवति। स्वागतानन्तरम् इति अस्माभिः परिचयः। अस्तु अस्तु एवम् आचार्य। हरि ओं नमो नमः। वाणी वीणा लसत्पाणि पंचाशद्वर्णरूपिणी वाणी वीणा लसत्पाणि पंचाशद्वर्णरूपिणी पादानत सुरश्रेणी निवासं कुरु मन्मुखे। शार्ङ्गधरदेवेन रचिते संगीतरत्नाकरे अयं मङ्गलश्लोकः तेन आरम्भं कुर्वे। सुप्रभातं, स्वागतं सर्वेभ्यः। प्रणम्यादौ वाणी विनायकौ स्मृत्वा च सौहार्दभावं गुरूणाम् अभ्यागतेभ्यः विद्वद्वरेभ्यः छात्रेभ्यश्च अनुसन्धानकर्तृभ्यः स्वागतम् अद्य व्याह्रियते मयात्र। मञ्चस्थाः केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिमहाभागाः श्रीनिवासाचार्याः, तथैव वयोज्येष्ठाः ज्ञानवृद्धाः तपोज्येष्ठाः कोटेमनी आचार्याः, शोधसंस्थानस्य सञ्चालकाः सुदर्शन महाभागः, तथा च उपसञ्चालकौ मनोज राजशेखरः तु दृश्यते अत्र,
अन्ये भारतस्य विविधकोणेभ्यः भारतस्य विविधेभ्यः राज्येभ्यः आगताः अत्र विद्वांसः विदुषः अनुसन्धानकर्तारश्च अस्याः कार्यशालायाः संयोजिका शिवानी भगिनी सर्वेभ्यः स्वागतं व्याहरन्ती अहं महान्तं मोदम् अनुभवन्ती अस्मि। पदवाक्यप्रमाणशास्त्रेषु अन्येषु च स्वस्वक्षेत्रेषु कृतभूरिपरिश्रमाः भवन्तः सर्वे अद्य आदिशङ्करनिलये समुपागताः इति अस्माकम् अहो भाग्यम् इति अहं मन्ये। आचार्यप्रणीतं ज्ञानमार्गमनुसरन्तः भवन्तः सर्वे, अतः सर्वेभ्यः सर्वे अत्र सङ्गताः इति अवधार्य मुमुद्यते मे मनः। भारतीयशास्त्रानुसन्धानपद्धतिविषये भवन्तः स्वविचारान् अत्र प्रकटयन्तु, चर्चां कुर्वन्तु। आचार्यात् प्राप्तं स्वमेधया पुष्टं सब्रह्मचारिभिः विमर्शं कृत्वा परिपुष्टम् अवाप्तं ज्ञानं कालक्रमेण परिपक्वतां याति इति उच्यते। अपरञ्च उपक्रमोपसंहारौ अभ्यासो अपूर्वताफलम् अर्थवादोपपत्ति च लिङ्गं तात्पर्यनिर्णये इति प्रसिद्धं वचनम्। अन्यतन्त्रसमाहरणं वा भवतु, प्रतिसंस्करणं वा भवतु, सम्पूर्णं वा स्यात्, शेषं तु ज्ञेयं शिष्टप्रयोगतः इति वचनम्। आयति काले छात्राः भवादृशानां शिष्टानां वाक्यमेव अङ्गीकुर्वन्ति। अतः द्विदिवसीयायाम् अस्यां कार्यशालायां स्वमतस्थापनं भवतु नाम, किन्तु अन्येषामपि विचाराः आद्रियन्ते चेत् क्षेत्रस्य लाभाय एव स्यात् इति मे अल्पमतिः। भर्तृहरिणा उक्तमेव प्रज्ञाविवेकं लभते भिन्नैः आगमदर्शनैः कियद्वा शक्यमुन्नेतुं स्वतर्कम् अनुधावतः। अतएव अन्येषां विचाराः अपि श्रोतव्याः। अतः सप्रश्रयं विज्ञापयामि वयोज्येष्ठान् तपोज्येष्ठांश्च यत् शुश्रूषा श्रवण ग्रहण धारण ऊहापोहादिकं कृत्वैव तत्त्वाभिनिवेशः स्यात् न अन्यथा। वादः संवादे परिणमेत न तु विवादे। तदा एव भारतीयशास्त्रानुसन्धानपद्धत्यो सामान्यानां रुचिः भवेत्, वर्धते च। Learn to unlearn and then learn again. So unlearning becomes difficult at times, but then we have to unlearn also to learn newly. चर्चा केवलं वाचः विग्लापनं मा भूत् इति प्रार्थयित्वा सर्वेभ्यः शुभाशंसाः वितीर्य पुनरेकवारं स्वागतवचोभिः सर्वान् मानयिष्ये। शुभं भवतु, भवतु शुभाय च क्षेमाय च। हरि ओम। धन्यवादः। धन्यवादाः। तत्र भवन्ति प्रोफेसर् माहुलीकर् महोदय, तस्याः विषये ईषदेव परिचयः मया क्रियते। तत्र चिन्मयशोधसंस्थानस्य आध्यक्षं वहन्ति इयं महोदया अत्र विराजते। तस्याः तपसः विषये किं वा वक्तव्यं? वेदविषये पुराणेषु अन्यत्र कृतभूरिपरिश्रमा इयम् अत्र उपस्थिता अस्ति इति मुमुद्यते अस्माकं मनः। अतः भवत्याः स्वागतं अस्माभिर्वक्तव्यमेव, इदं तु अस्माकं दायित्वम्। अतः भवत्याः स्वागतम् अहम् अब्रवीमि। संस्थापक्षतः कार्यक्रमपक्षतः स्वागतं भवत्याः। इदानीम् अहं प्रार्थये, मञ्चस्थान् प्रार्थये दीपप्रज्वालनार्थं सर्वे प्रस्थिताः भवन्तु।
सेण्ट्रल् संस्कृतविश्वविद्यालये कुलपतयः इति केवलम् उपाधिः तेषां, किन्तु संस्कृतशास्त्ररक्षणपोषणसंशोधनवर्धनादिविषयेषु बद्धादराः, अस्माकम् आदर्शभूताः, अत्यन्तं श्रद्धेयाः, तेषां वयं सादरं धन्यवादान् समर्पयामः। अधुना अस्य CAF शोधसंस्थायाः निदेशकवर्यं प्रोफेसर् सुदर्शनमहोदयम् अस्मान् उद्दिश्य अस्मिन् विषये कानिचित् वाक्यानि वदतु इति सम्प्रार्थये। सर्वेभ्यो नमस्कारः। अहम् इदानीम् अतीव सन्तोषम् अनुभवामि। किमिति चेत् दिनद्वयम् आयोजितायाम् अस्यां वर्क्शाप् मध्ये बहवः पण्डिताः अत्र आगताः इत्यतः अधिकं सन्तोषम् अनुभवामि। द्वितीयं तु अस्माकं शोधसंस्थाने एव विनियोगरूपेण स्वीकृतः, तस्मादपि अतीव सन्तोषम् अनुभवामि। गतवर्षे एतद् वर्क्शाप् तु शास्त्रसंरक्षणाय एव आयोजितम्। गतवर्षे झासार् अत्र आगताः, ते मां प्रति अपृच्छत् तत् शास्त्रसंरक्षणाय अत्र किं करोति, भवतः लक्ष्यं किमपि अस्ति वा इति। मया उक्तवान् अत्र सेमिनार् करोति, वर्क्शाप् करोति, छात्राणां स्पर्धायां किञ्चिदपि कार्यं करोति, किन्तु तद् सामान्यरूपमेव, अन्यत् किमपि आलोचयतु इति मां प्रति उक्तवान्। तदनन्तरं मम मनसि एका चिन्ता आगता। तदर्थं प्रतिवर्षम् एकं शास्त्रसदस् इति रूपेण अत्र आयोजयितुम् इच्छामि। दिनद्वयं वा 5 दिनं वा तत्र आयोजयितुम् इच्छामि। तदर्थं व्याकरणे वेदान्ते भिन्नभिन्नविषयेषु चर्चां कृत्वा एव तत्र अग्रे गन्तुम् इच्छामि। इदानीं तु दिनद्वयम् आयोजितायां वर्क्शाप् मध्ये तद् सम्यक् एव भवतु, सम्यक् रीत्या चर्चां करोतु, सम्यक् रूपेण एव तद् पर्यवसानं तत्र भवेत् इति भवतु इति प्रार्थयामि। नमस्कारः। CAF शोधसंस्थायाः निदेशकवर्येभ्यः प्रोफेसर् सुदर्शनवर्येभ्यः धन्यवादाः। मञ्चे विराजमानेभ्यः सर्वेभ्यः ज्येष्ठेभ्यः धन्यवादाः समर्प्यन्ते। अधुना अत्र अस्य प्रारम्भिकसत्रस्य समाप्तिः भविष्यति, अनन्तरं द्वितीयसत्रम् आरभ्यते। द्वितीयसत्रस्य आदौ प्रास्ताविकवाक्यानि उपस्थापयति अस्य कार्यक्रमस्य मुख्यसंयोजिका कर्नाटकसंस्कृतविश्वविद्यालयस्य व्याकरणविभागस्य शास्त्रनिकायस्य अध्यक्षा प्रोफेसर् शिवानी महाभागा। तदुत्तरं द्वितीयसत्रे आरम्भे अस्य कार्यक्रमस्य आशयभाषणं तथा वेदान्ते अनुसन्धानपद्धतेः विचाराञ्च उपस्थापयन्ति आचार्याः प्रोफेसर् कोटेमने रामचन्द्रभट् वर्याः इति कार्यक्रमस्य अत्र समाप्तिः भवति। सर्वेभ्यः धन्यवादाः समर्प्यन्ते। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। परमादरणीयाः नानाशास्त्रविषय अभिज्ञाताः आचार्याः कोटमने रामचन्द्रवर्याः, शास्त्रदक्षाः
प्रशासनदक्षाश्च केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतयः श्रीनिवासवर्केडिवर्याः महातपस्विनी ज्ञानतपस्विनी गौरी महुल्कर् वर्या अत्र विराजमानाः वसन्तकुमारभट्टवर्याः विद्वांसः सुद्दिम्नाचार्याः मल्हार् कुलकर्णिवर्याः अस्य वर्गस्य संयोजकाः देवदत्त सरवडवर्याः महाबलेश्वरभट्टवर्याः अत्र समागताः विद्वांसः सर्वेषां नमस्कारः स्वागतं च। सत्रस्य आरम्भात् प्राक् अत्र किं भवेत्, किं भावयेत्, केन भावयेत्, कथं भावयेत् इति किञ्चित् प्रस्तौतुम् इच्छामि। अत्र कुलपतयः किञ्चित् सुष्ठु अत्र उक्तमस्ति। एकं तु शास्त्रदृष्टिः शास्त्रसृष्टिः इति कश्चन विषयः, तत्रैव अस्माकम् अवधानं भवेत्। पुनः इतोपि बहु सम्यक् उक्तं, लोकः पूर्वरूपम्, आलोकः उत्तररूपं, योगः सन्धिः, प्रयोगः अनुसन्धानम् इत्यधिशोधम् इति। एतत् विषये अयं विषयः अपि मनसि संस्थाप्य अस्माभिः अग्रे गन्तव्यम्। अत्र वेदविज्ञानगुरुकुलात् महाबलेश्वरभट्टवर्यैः अनुसन्धानक्षेत्रे किञ्चित् कार्यं करणीयमिति उक्तं। तदनु अस्माभिः प्रयागराज रिसर्च् विङ्ग् प्रयागराज ललित् कुमार् त्रिपाठिवर्याः पुनः देवदत्तसरोढवर्याः तेषामपि सहयोगेन अत्र आचार्य कोटेमने रामचन्द्रवर्याणां मार्गदर्शने कर्णाटकसंस्कृतविश्वविद्यालयस्य सहयोगेन च किञ्चित् अनुसन्धानक्षेत्रे अस्मदीयम् अनुसन्धानं किं भवेत् इति कश्चन विचारः करणीयः इति चिन्तितम् अस्माभिः। एवम् आन्लैन् बहूनि अस्माभिः कृतानि। तदा अस्माकं गणः श्रुति भास्करभट्ट इत्यादयः, पुनः वेदविज्ञानगुरुकुलात् रवि पुनः इत्यादयः बहवः, पुनः तत्र प्रयागराजतः अपि सर्वे वयम् एतादृशम् अनुसन्धानपद्धतिः, शास्त्रानुसन्धानपद्धतिः का इति शास्त्रग्रन्थान् परिशील्य किञ्चित् तत्र पश्यामः इति धिया तत्र अस्माभिः केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिमहोदयाः तत्र निवेदिताः एवं कर्तुम् इच्छामः इति। तेषाम् एकमेव एवम् आसीत्, भवन्तः कुर्वन्तु, सत्राणि कुर्वन्तु, तत्र पुनः प्रस्तावं कुर्वन्तु, सर्वान् आह्वयन्तु, तत्र आर्थिकसाहाय्यं दीयते, किन्तु किञ्चित् फलरूपेण किञ्चित् तत्र भवेत् अन्तिमम् इति उक्तं तैः। तावदेव तेषां निवेदनमासीत्। तत् दृष्ट्या अस्माभिः किं कृतम् इत्युक्ते, गणशः इदानीं वैयाकरण अनुसन्धानपद्धतिः, पुनः मीमांसानुसन्धानपद्धतिः, न्यायानुसन्धानपद्धतिः, एवं भिन्नभिन्न शास्त्रेषु अनुसन्धानपद्धतिः कथं प्रवर्तते, तत्र कथं का विचारधारा तत्र ये कर्तारः भवन्ति तेषाम् आसीत् इति अस्माभिः गणशः मासद्वयं यावत् अस्माभिः कार्यं कृतं। तत्र सप्ताहे एकवारं मेलनं, सप्ताहपर्यन्तं गणशः कार्यं, सप्ताहे एकवारं प्रस्तुतिः, एवम् अस्माभिः इदानीं गत 6 मासेषु अस्माभिः कार्यं कृतम्। अस्य प्रथमसत्रं कर्णाटकसंस्कृतविश्वविद्यालये जून् 2024 मध्ये आयोजितं। तत्तु परिचयसत्रमासीत्। तत्र किं करणीयं, कथं करणीयम् इत्यादिकम् अस्माभिः निश्चितं। तदनुरोधेन तत्र एतावत्पर्यन्तं जून् आरभ्य एतावत्पर्यन्तं तत्र विद्वांसः स्वक्षेत्रे स्वग्रन्थे कार्यं कृत्वा तत्र अद्य पुनः द्वितीयसत्रे तेषां प्रस्तावः क्रियते। अत्र एवम् अस्माभिः निर्णीतं, एकगणशः प्रस्तुतिः, तत्र विद्वांसः आगताः निरीक्षकरूपेण, ते निरीक्षणं कृत्वा वयं समीचीनमार्गे स्मः वा अथवा अन्यत् किं कर्तुं शक्यते, कथं करणीयम् इत्यादि तत्र निरीक्षणं कृत्वा ज्ञानवृद्धाः कथयन्ति। पुनः इतरशास्त्रेभ्यः अपि अस्माभिः इदानीं मोडर्न् स्कालर्स् अपि आर् आल्सो इन्वैटेड्
किमर्थमिति एतत् दृष्ट्वा इदानीम् आधुनिक रिसर्च् मेथडालजि न्यू मोडर्न् रिसर्च् मेथडालजि पुनः परम्परागतं रिसर्च् मेथडालजि एतस्य कथं तत्र एवं कनेक्षन् कथं भवति इत्यादिकं पश्यामः इति एतादृशं त्रिषु त्रिधा अस्माभिः तत्र विद्वांसः विभक्ताः सन्ति अत्र किं करणीयम् इत्युक्ते तदपि किञ्चित् गतसत्रे जून् 2024 मध्ये यत् कृतं तत्र देर् आर् फ्यू रिसर्च् क्वश्चिन्स् तत्र केचन प्रश्नाः उत्थापिताः अहं किञ्चित् पठामि तदनु अस्माभिः कार्यं कृतं किञ्चित् सो फस्ट् क्वश्चन् इस् वाट् डस् रिसर्च् मीन् इन् युवर् स्पेसिफिक् डिसिप्लिन् कुड यू प्रोवैड् एन् एक्साम्पल् इट् वास् द फस्ट् क्वश्चन् how do you define research in the context of discovering new facts what steps are essential for conducting effective research then can you describe the Bharatiya approach to crafting a research thesis in what ways does the Bharatiya approach incorporate traditional knowledge systems into research methodologies. And sixth question is, what are the points of convergence and points of divergence between traditional and modern research methodology and how to integrate them? How to adapt modern statistics and probability to IKS? How to bring first person inquiry means Swanubhava and Aparokshanubhuti to modern research as valid pramana. How to bring acceptance of other traditional pramanas? Who is the adhikari for research? What are the qualities of a good researcher? So, एते प्रश्नाः तत्र उत्थापिताः सन्ति तत्रैव चर्चापि जाता किञ्चित् अग्रेपि अस्माभिः एतद्विषये कार्यं कृतम् अत्र प्रस्तुतिनिमित्तं किं किं द्रष्टव्यम् अत्र किं किं मनसि स्थापनीयम् इत्यपि किञ्चित् उक्त्वा अहं विरमामि सो फ्यू कन्सिडरेशन्स् एकं तु यदा भवन्तः स्वशास्त्रे विचारं कृत्वा अत्र प्रस्तुतिं कुर्वन्ति एतान् विषयान् मनसि निधाय प्रस्तुतिं कुर्वन्तु इति प्रार्थना तत्र अनुसन्धाने कः अधिकारी इति स्वशास्त्रदृष्ट्या विचारः पुनः रिसर्च् ऐडिया कथं रिसर्च् ऐडिया भवेत् अथवा स्वशास्त्रे कथम् ऐडिया आसीत् इति वा विचारं कर्तुं शक्नुमः एतदेव करणीयम् इति नास्ति एवं जस्ट् ऐ एम् प्रेसेण्टिङ्ग् फ्यू पायिण्ट्स् हौ टु फैण्ड् अ रिसर्च् गेप् इदानीं भवन्तः जानन्ति थीसिस् सर्वे इदानीं PhD कुर्वन्ति किन्तु तत्र रिसर्च् गेप् अथवा रिसर्च् क्वश्चिन्स् अस्माभिः द्रष्टुमेव न शक्यते तर्हि इदानीं हौ टु फैण्ड् अ रिसर्च् गेप् उदाहरणम् इदानीम् अष्टाध्यायी आसीत् अष्टाध्यायी ग्रन्थः पूर्णः एव किन्तु तदनन्तरं तत्र ईषत् उक्तानुक्तदुरुक्तानां किञ्चित् गेप् दृष्टमिति वार्तिकानाम् आगमनं तदनन्तरं तत्रापि गेप् दृष्टमिति महाभाष्यं व्याख्या भाष्यं जातम् एतादृशं हौ टु फैण्ड् रिसर्च् गेप् इति पुनः रिसर्च् क्वश्चिन्स् अत्र क्वश्चिन्स् आर् वेरि वेरि इम्पोर्टेण्ट् महाभाष्यं पश्यन्ति चेदपि प्रश्नाः एव तत्र प्रश्नैः एव तत्र रिसर्च् अनुसन्धानप्रस्तुतिः अस्ति अतः रिसर्च् क्वश्चिन्स् कथं भवेत् अत्र कथम् आसीत् स्वशास्त्रे रिसर्च् क्वश्चिन्स् कथम् अनुसन्धानप्रश्नाः कथम् आसन् इति पुनः विषयस्य चयनं कथं कृतं तेनैव कथं करणीयमिति भवति अस्माकम् अतः अत्र विषयस्य चयनं कथं रिव्यू आफ् लिटरेचर् इदानीं महाभाष्ये वा इतरशास्त्रेषु वा तत्र रिव्यू आफ् लिटरेचर् कथं कृतमस्ति इदानीम् अस्माभिः वेस्टर्न् मेथडालजि एव तदर्थम् अनुसरणीयं वा अथवा अस्मदीयं किञ्चित् अस्ति वा इति दर्शनं पुनः शीर्षकस्य निर्धारणम् अप्रोप्रियेट् टैटिल् फैण्डिङ्ग् अप्रोप्रियेट् टैटिल् अस्माकं शास्त्रग्रन्थेषु कथं शीर्षकं कृतम् अथवा कथं शीर्षकम् अस्ति तथैव अस्माभिः कथं कर्तुं शक्यते इदानीं टैटिल् सब् टैटिल्स् इत्यादिकं डेटा प्रिपरेशन् कथं विषयसङ्ग्रहः करणीयः तत्र कथं कृतमस्ति स्वशास्त्रे इति पुनः कण्टेण्ट् फ्लो अथवा इण्डेक्सिङ्ग् कण्टेण्ट् फ्लो कथं भवेत् इति पुनः अनालिसिस् कथं कृतमस्ति टाप् लेवल् अनालिसिस्
स्वशास्त्रे कथं शास्त्रकारेण अनालिसिस् विश्लेषणं कृतम् इति दृष्टान्ताः उदाहरणानि कथं स्वीकृतानि इति दीस् आर् द फ्यू पायिण्ट्स् वी हेव् नोटेड् डौन् सो इतः परमपि अत्रापि वयं चर्चां कुर्मः इतोपि किं किं तत्र भवेत् इति एतदनुगुणम् अस्माभिः तत्र अग्रेपि गन्तुं शक्यते अतः गणस्य कृते निवेदनमेकम् एतादृशं अनुसन्धानपद्धतिविषयम् आश्रित्य स्वग्रन्थे यदस्ति तावदेव अत्र कुर्वन्तु इति अत्र तु दिस् इस् वेरि क्लोस्ड् मीटिङ्ग् अत्र अनुसन्धानपद्धतिविषये एव भवेत् इति अत्रापि कथं कृतमस्ति इत्युक्ते 30 मिनिट्स् प्रस्तुतिः भवति 30 मिनिट्स् 10 मिनिट्स् चर्चा आल्सो प्रश्नान् अपि प्रष्टुं शक्नुवन्ति बट् एव्रिथिङ्ग् टुवर्ड्स् शास्त्रानुसन्धानपद्धतिः एव पुनः अद्य श्वः मध्याह्नपर्यन्तं प्रस्तुतिः चर्चा एवं भवति तत्र ज्येष्ठानां प्रस्तुतिः अपि किञ्चित् भवति तदनन्तरं मध्याह्नात् परम् अभिलेखनं डॉक्युमेण्टेशन् एतदत्र कृतम् एवं भाषणं कृत्वा वयं न गच्छामः उपविश्य तत्र डॉक्युमेण्टेशन् कृत्वा विलिख्य पुनः सायङ्काले इतः गमनं अद्य अस्मिन् सत्रे एव अग्रिमसत्रं कुत्र भवति पुनः के तत्र भवन्ति कस्मिन् विषये इत्यादिकं निर्णयः अपि अस्माभिः क्रियते इति अत्र एतादृशकार्यार्थम् अवकाशं दत्तवन्तः केन्द्रीयसंस्कृतविश्वविद्यालयः कुलपतेः तस्य कुलपतेः तेषां गणश्च पुनः अत्र चिन्मय इंटर्नेशनल फाउंडेशन शोधसंस्थान अध्यक्षा निदेशकः तेषां गणः आचार्याणां मार्गदर्शनं पुनः अन्ये संयोजकाः देवदत्त सर्वडे महोदयाः महाबलेश्वर भट्टवर्याः मम गणीयाः सर्वान् प्रणम्य विरमामि।